गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः तस्मै श्री गुरवे नमः। दत्तात्रेय समारम्भाम् नृसिंहादिकमध्यमाम् सच्चिदानन्दपर्यन्ताम् वन्दे गुरुपरम्पराम्। हंसाभ्याम् परिवृत्तहार्तकमले शुद्धे जगत्कारणम् विश्वाकारमनेकदेहनिलयम् स्वच्छन्दमानन्दकम् सर्वाकारमखण्डचिद्घनरसम् पूर्णम् ह्यनन्तम् शुभम् प्रत्यक्षाक्षरविग्रहम् गुरुवरम् ध्यायेद्विभुम् शाश्वतम् ध्यायेद्विभुम् शाश्वतम्। नमामि सद्गुरुम् शान्तम् प्रत्यक्षशिवरूपिणम् शिरसा योगपीठस्थम् मुक्तिकाम्यार्थसिद्धये प्रातः शिरसि शुक्लाब्जेः द्विनेत्रम् द्विभुजम् गुरुम् वराभयकरम् शान्तम् स्मरेत्तन्नामपूर्वकम्। प्रसन्नवदनाम्भोजम् सर्वदेवस्वरूपिणम् तत्पादोदकजाम् धाराम् निपतन्तीम् स्वमूर्धनि तया संक्षालयेद्बाह्यम् आन्तरम् दैहिकम् मलम् तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। तीर्थानि दक्षिणे पादे वेदास्तन्मुखमाश्रिताः पीयूषभाजनम् हंहो सद्गुरोः करनेत्रयोः आपादमौलिपर्यन्तम् गुरूणामाकृतिम् स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः। ऋषयऊचुः गुह्याद्गुह्यतरा सारा गुरुगीता विशेषतः तव प्रसादाच्छ्रोतव्या ताम् सर्वाम् ब्रूहि सूतनः। सूत उवाच कैलासशिखरे रम्ये भक्तानुग्रहतत्परम् प्रणम्य पार्वती भक्त्या शङ्करम् परिपृच्छति। पार्वत्युवाच नमस्ते देवदेवेश परात्पर जगद्गुरो सदा शिवमहादेव गुरुदीक्षाम् प्रयच्छ मे। भगवन् सर्वधर्मज्ञ व्रतानामुत्तमोत्तमम् ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमद्भुतम्। केन मार्गेण भो स्वामिन् देही ब्रह्ममयो भवेत्
कुरु मेऽनुग्रहम् देव नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवी त्वम् त्वद्भक्त्या तद्वदाम्यहम् लोकोपकारकः प्रश्नः कृतः केनापि नो पुरा यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुः स्मृतः विकल्पम् यस्तु वीता स भवेत् पातकी गुरौ दुर्लभम् त्रिषु लोकेषु तच्छृणु प्रवदाम्यहम् गुरुम् ब्रह्म विना नान्यत् सत्यम् सत्यम् वरानने वेदशास्त्र पुराणानि चेतिहासादिकानि च मन्त्रतन्त्रादिविद्याश्च स्मृतिरुच्चाटनादिकम् शैवशाक्तागमादीनि अन्ये च बहवो मताः भ्रामका सर्व एवैते जीविनामल्पचेतसाम् यज्ञो व्रतम् तपोदानम् जपस्तीर्थम् तथैव च सर्वेषामेव जन्तूनाम् सर्वे मार्गाः प्रतारकाः जपस्तपो व्रतम् तीर्थम् यज्ञोदानम् तथैव च गुरुतत्त्वम् अविज्ञाय सर्वम् व्यर्थम् भवेत्प्रिये गुरोर्विद्यात्मनो नान्यत् सत्यम् सत्यम् न संशयः तल्लाभार्थम् प्रयत्नस्तु कर्तव्यो हि मनीषिभिः रूढा विद्या जगन्माया देहे स्थित्वान्तरूपिणी तद्वारः प्रकाशश्च गुरुशब्देन कथ्यते यदङ्घ्रिकमलद्वन्द्वम् द्वन्द्वताप निवारकम् तारकम् भवसिन्धोश्च तम् गुरुम् प्रणमाम्यहम् देही ब्रह्म भवेद्यस्मात् तदिदानीम् प्रकाशये सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात् गुरोः पादोदकम् पीत्वा धृत्वा शिरसि पावनम् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलम् नरः शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः गुरोः पादोदकम् देवी संसारार्णवतारकम् अविद्यामूलनाशाय जन्मकर्म निवृत्तये ज्ञानवैराग्यसिद्ध्यर्थम् गुरुपादोदकम् पिबेत् गुरुपादोदकम् पानम् गुरोरुच्छिष्टभोजनम् गुरुमूर्ते सदा ध्यानम् गुरुस्तोत्रम् परो जपः स्वदेशिकस्यैव च नाम कीर्तनम् भवेदनन्तस्य शिवस्य कीर्तनम्
ಸ್ವದೇಶಿಕಸ್ಯೈವ ಚ ರೂಪಚಿಂತನಂ ಭವೇದನಂತಸ್ಯ ಶಿವಸ್ಯ ಚಿಂತನಂ ಯತ್ಪಾದಪಾಂಸವಃ ಸಂತಃ ತೇಪಿ ಸಂಸಾರವಾರಿಧೇಃ ಸೇತುಬಂಧಾಯ ಕಲ್ಪಂತೆ ದೇಶಿಕಂ ತಮುಪಾಸ್ಮಹೇ ಕಾಶೀಕ್ಷೇತ್ರಂ ನಿವಾಸಶ್ಚ ಜಾಹ್ನವೀ ಚರಣೋದಕಂ ಗುರುರ್ವಿಶ್ವೇಶ್ವರಃ ಸಾಕ್ಷಾತ್ ತಾರಕಂ ಬ್ರಹ್ಮ ನಿಶ್ಚಿತಂ ಗುರುಪಾದಾಂಕಿತಂ ಯತ್ರ ಗಯಾ ಸಾಧೋಕ್ಷಜೋದ್ಭವ ತೀರ್ಥರಾಜ ಪ್ರಯಾಗೋಸೌ ಗುರುಮೂರ್ತ್ಯೈ ನಮೋ ನಮಃ ಗುರುಮೂರ್ತಿಂ ಸ್ಮರೇ ನಿತ್ಯಂ ಗುರೋರ್ನಾಮ ಸದಾ ಜಪೇತ್ ಗುರೋರಾಜ್ಞಾಂ ಪ್ರಕುರ್ವೀತ ಗುರೋರನ್ಯಂ ನ ಭಾವಯೇತ್ ಗುರುವಕ್ತ್ರಸ್ಥಿತಾ ವಿದ್ಯಾ ಪ್ರಾಪ್ಯತೆ ತತ್ಪ್ರಸಾದತಃ ತಸ್ಮಾತ್ ತಂ ದೇಶಿಕಂ ಧ್ಯಾಯೇತ್ ಯಥಾ ಯೋಷಿತ್ ಪ್ರಿಯಂ ಸ್ವಕಂ ಸ್ವಾಶ್ರಮಂ ಚ ಸ್ವಜಾತಿಂ ಚ ಸ್ವಕೀರ್ತಿಂ ಪುಷ್ಟಿವರ್ಧನಂ ಏತತ್ ಸರ್ವಂ ಪರಿತ್ಯಜ್ಯ ಗುರುಮೇವ ಸಮಾಶ್ರಯೇತ್ ಅನನ್ಯಾಶ್ಚಿಂತಯಂತೋ ಯೇ ಧ್ರುವಂ ತೇಷಾಂ ಪರಂ ಪದಂ ತಸ್ಮಾತ್ ಸರ್ವ ಪ್ರಯತ್ನೇನ ಗುರೋರಾರಾಧನಂ ಕುರು ಗುರೋರ್ಮುಖಾಚ್ಛ ಸಂಪ್ರಾಪ್ಯ ದೇವಿ ಬ್ರಹ್ಮಾತ್ಮ ಸಂವಿದಂ ತ್ರೈಲೋಕ್ಯ ಸ್ಫುಟ ವಕ್ತಾರೋ ದೇವರ್ಷಿ ಪಿತೃಮಾನವಾಃ ಗುಕಾರಶ್ಚಾಂಧಕಾರೋ ಹಿ ಋಕಾರಸ್ತೇಜ ಉಚ್ಯತೆ ಅಜ್ಞಾನಗ್ರಾಸಕಂ ಬ್ರಹ್ಮ ಗುರುರೇವ ನ ಸಂಶಯಃ ಗುಕಾರಶ್ಚಾಂಧಕಾರಸ್ತು ಋಕಾರಸ್ತನ್ನಿರೋಧಕಃ ಅಂಧಕಾರ ವಿನಾಶಿತ್ವಾತ್ ಗುರುರಿತ್ಯಭಿಧೀಯತೆ ಗುಕಾರಸ್ಯಾದ್ಗುಣಾತೀತೋ ರೂಪಾತೀತೋ ಋಕಾರಕಃ ಗುಣರೂಪವಿಹೀನತ್ವಾತ್ ಗುರುರಿತ್ಯಭಿಧೀಯತೆ ಗುಕಾರ ಪ್ರಥಮೋ ವರ್ಣೋ ಮಾಯಾದಿಗುಣಭಾಸಕಃ ಋಕಾರೋಸ್ತಿ ಪರಂ ಬ್ರಹ್ಮ ಮಾಯಾಭ್ರಾಂತಿ ವಿಮೋಚಕಃ ಏವಂ ಗುರುಪದಂ ಶ್ರೇಷ್ಠಂ ದೇವಾನಾಮಪಿ ದುರ್ಲಭಂ ಹಾ ಹಾ ಹೂ ಹೂ ಗಣೈಶ್ಚೈವ ಗಂಧರ್ವೈರಪಿ ಪೂಜಿತಂ ತೇಷಾಂ ಚ ಸರ್ವೇಷಾಂ ನಾಸ್ತಿ ತತ್ವಂ ಗುರೋಃ ಪರಂ ಗುರೋರಾರಾಧನಂ ಕಾರ್ಯಂ ಸ್ವಜೀವತ್ವಂ ನಿವೇದಯೇತ್ ಆಸನಂ ಶಯನಂ ವಸ್ತ್ರಂ ವಾಹನಂ ಭೂಷಣಾದಿಕಂ ಸಾಧಕೇನ ಪ್ರದಾತವ್ಯಂ ಗುರೋಃ ಸಂತೋಷಕಾರಣಂ ಕರ್ಮಣಾ ಮನಸಾ ವಾಚಾ ನಿತ್ಯಮಾರಾಧಯೇದ್ಗುರುಂ ದೀರ್ಘದಂಡಂ ನಮಸ್ಕುರ್ಯಾತ್ ನಿರ್ಲಜ್ಜೋ ಗುರುಸನ್ನಿಧೌ ಶರೀರಮರ್ಥಂ ಪ್ರಾಣಾಂಶ್ಚ ಸದ್ಗುರುಭ್ಯೋ ನಿವೇದಯೇತ್ ಆತ್ಮಾನಮಪಿ ದಾಸ್ಯಾಯ ವೈದೇಹೋ ಜನಕೋ ಯಥಾ ಶರೀರಮರ್ಥಂ ಪ್ರಾಣಾಂಶ್ಚ ಸದ್ಗುರುಭ್ಯೋ ನಿವೇದಯೇತ್
आत्मानमपि दास्याय वैदेहो जनको यथा गुरुरेव जगत्सर्वम् ब्रह्म विष्णु शिवात्मकम् गुरोः परतरम् नास्ति तस्मात् सम्पूजयेत् गुरुम् यस्यानुग्रहमात्रेण हृद्युत्पद्येत तत्क्षणात् ज्ञानम् च परमानन्दः सद्गुरुः शिव एव सः भस्मकीटविडन्तम् हि देहम् स्थूलम् वरानने तन्मूत्ररुधिराम् त्रास्ति मलमांसादिभाजनम् संसारवृक्षमारूढाः पतन्तो नरकार्णवे सर्वे येनोद्धृता लोकाः तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परम् ब्रह्म तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारम् व्याप्तम् येन चराचरम् तत्पदम् दर्शितम् येन तस्मै श्रीगुरवे नमः देहे जीवत्वमापन्नम् चैतन्यम् निष्कळम् परम् त्वम् पदम् दर्शितम् येन तस्मै श्रीगुरवे नमः अखण्डम् परमार्थम् सत् ऐक्यम् च त्वम् ततो शुभम् असिना दर्शितम् येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्न नीराजितपदाम्बुजम् वेदान्ताम्बुजसूर्याभम् श्रीगुरुम् शरणम् व्रजेत् चैतन्यम् शाश्वतम् शान्तम् मायातीतम् निरञ्जनम् नादबिन्दुकलातीतम् तस्मै श्रीगुरवे नमः स्थावरम् जङ्गमम् चेति यत्किञ्चिज्जगतीतले व्याप्तम् यस्य चिता सर्वम् तस्मै श्रीगुरवे नमः त्वम् पिता त्वम् च मे माता त्वम् बन्धुस्त्वम् च दैवतम् संसारप्रीतिभङ्गाय तुभ्यम् श्रीगुरवे नमः यत्तत्तया जगत्तत्त्वम् यत्प्रकाशेन भायुतम् नन्दनम् च यदानन्दात् तस्मै श्रीगुरवे नमः येन चेतयता पूर्य चित्तम् चेतयते नरः जाग्रत्स्वप्नसुषुप्त्यादौ तस्मै श्रीगुरवे नमः यस्य ज्ञानादिदम् विश्वमदृश्यम् भेदभेदतः तत्स्वरूपावशेषम् च तस्मै श्रीगुरवे नमः ययेव कार्यरूपेण कारणेनापि भाति च कार्यकारणनिर्मुक्तः तस्मै श्रीगुरवे नमः ज्ञानशक्तिस्वरूपाय कामितार्थप्रदायिने भुक्तिमुक्तिप्रदात्रे च तस्मै श्रीगुरवे नमः अनेकजन्म सम्प्राप्त कर्मकोटिविदागिने ज्ञानानलप्रभावेण तस्मै श्रीगुरवे नमः न गुरोरधिकम् तत्त्वम् न गुरोरधिकम् तपः
న గురోరధికం జ్ఞానం తస్మై శ్రీ గురవే నమః. మన్నాథ శ్రీ జగన్నాథో మద్గురుస్త్రి జగద్గురుః మమాత్మా సర్వభూతాత్మా తస్మై శ్రీ గురవే నమః. గురురాదిరనాదిశ్చ గురుః పరమదైవతం గురోః సమానః కో వాస్తి తస్మై శ్రీ గురవే నమః. ఏక ఏవ పరో బంధుః విషమే సముపస్థితే నిస్పృహః కరుణా సింధుః తస్మై శ్రీ గురవే నమః. గురుమధ్యే స్థితం విశ్వం విశ్వమధ్యే స్థితో గురుః విశ్వరూపో విరూపోऽసౌ తస్మై శ్రీ గురవే నమః. భవారణ్య ప్రవిష్టస్య దిగ్మోఘభ్రాంతచేతసః येन సందర్శితః పంథాః తస్మై శ్రీ గురవే నమః. తాపత్రయాగ్నితప్తానాం శ్రాంతానాం ప్రాణినాముమే గురురేవ పరా గంగా తస్మై శ్రీ గురవే నమః. హేతవే సర్వజగతాం సంసారార్ణవసేతవే ప్రభవే సర్వవిద్యానాం శంభవే గురవే నమః. ధ్యానమూలం గురోర్మూర్తిః పూజామూలం గురోః పదం మంత్రమూలం గురోర్వాక్యం మోక్షమూలం గురోః కృపా. హరణం భవరోగస్య తరణం క్లేశవారిధేః భరణం సర్వలోకస్య శరణం చరణం గురోః. శివేరుష్టే గురుస్త్రాత గురోరుష్టేన కశ్చన తస్మాత్ పరగురుం లబ్ధ్వా తమేవ శరణం వ్రజేత్. అత్రినేత్ర శివః సాక్షాత్ ద్విభుజశ్చాపరో హరిః యో చతుర్వదనో బ్రహ్మ శ్రీగురుః కథితః ప్రియే. నిత్యాయ నిర్వికారాయ నిరవధ్యాయ యోగినే నిష్కళాయ నిరీహాయ శివాయ గురవే నమః. శిష్యహృత్పద్మసూర్యాయ సత్యాయ జ్ఞానరూపిణే వేదాంతవాక్యవేద్యాయ శివాయ గురవే నమః. ఉపాయోపేయ రూపాయ సదుపాయ ప్రదర్శినే అనిర్వాచ్యాయ వాచ్యాయ శివాయ గురవే నమః. కార్యకారణ రూపాయ రూపారూపాయ తే సదా అప్రమేయ స్వరూపాయ శివాయ గురవే నమః. దృగ్దృశ్య ద్రష్టృరూపాయ నిష్పన్న నిజరూపిణే అపారాయ ద్వితీయాయ శివాయ గురవే నమః. గుణాధారాయ గుణినే గుణవర్జిత రూపిణే
जन्मिने जन्महीनाय शिवाय गुरवे नमः। अनाद्याय अखिलाद्याय मायिने गतमायिने अरूपाय स्वरूपाय शिवाय गुरवे नमः। सर्वमन्त्रस्वरूपाय सर्वतन्त्रस्वरूपिणे सर्वगाय समस्ताय शिवाय गुरवे नमः। मनुष्यचर्मणा बद्धः साक्षात् परशिवः स्वयम् गुरुरित्यभिधाम् गृह्णन् गूढः पर्यटति क्षितौ। शिववदृश्यते साक्षात् श्रीगुरुः पुण्यकर्मणाम् नरवदृश्यते सैव श्रीगुरुः पापकर्मणाम्। श्रीनाथचरणद्वन्द्वम् यस्याम् दिशि विराजते तस्यै दिशे नमस्कुर्यात् भक्त्या प्रतिदिनम् प्रिये। तस्यै दिशे सततमञ्जलिरेष नित्यम् प्रक्षिप्यते मुखरितालयुतप्रसूनैः। जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वस्थितिप्रलयनाटक नित्यसाक्षी। पुरसा शिरसा चैव मनसा वचसा दृशा पद्भ्याम् कराभ्याम् कर्णाभ्याम् प्रणामोष्टाङ्ग उच्यते। गुरोः कृपा प्रसादेन ब्रह्म विष्णु महेश्वराः समर्थास्तत्प्रसादो हि केवलम् गुरुसेवया। देवकिन्नर गन्धर्वाः पितरो यक्षचारणाः मुनयो नैव जानन्ति गुरुशुश्रूषणे विधिम्। मदाहङ्कारगर्वेण तपो विद्याबलान्विताः संसारकुहरावर्ते पतिता घटयन्त्रवत्। ध्यानम् शृणु महादेवी श्रीगुरोः कथयामि ते सर्वसौख्यकरम् तद्वत् भुक्तिमुक्तिप्रदायकम्। श्रीमत्परब्रह्म गुरुम् स्मरामि श्रीमत्परब्रह्म गुरुम् भजामि श्रीमत्परब्रह्म गुरुम् वदामि श्रीमत्परब्रह्म गुरुम् नमामि। ब्रह्मानन्दम् परमसुखदम् केवलम् ज्ञानमूर्तिम् द्वन्द्वातीतम् गगनसदृशम् तत्त्वमस्यादिलक्ष्यम्। एकम् नित्यम् विमलमचलम् सर्वधी साक्षिभूतम् भावातीतम् त्रिगुणरहितम् सद्गुरुम् तम् नमामि। आनन्दमानन्दकरम् प्रसन्नम् ज्ञानस्वरूपम् निजबोधयुक्तम् योगीन्द्रमीड्यम् भवरोगवैद्यम् श्रीमद्गुरुम् नित्यमहम् नमामि। नित्यम् शुद्धम् निराभासम् निराकारम् निरञ्जनम् नित्यबोधचिदानन्दम् गुरुम् ब्रह्म नमाम्यहम्। हृदम्बुजे कर्णिकमध्यसंस्थे सिंहासने संस्थित दिव्यमूर्तिम् ध्यायेद्गुरुम् चन्द्रकलाप्रकाशम् सच्चित्सुखाभीष्टवरम् ददानम्।
श्वेताम्बरम् श्वेतविलेपपुष्पम् मुक्ताविभूषम् मुदितम् त्रिनेत्रम् वामाङ्कपीठस्थितदिव्यशक्तिम् मन्दस्मितम् सान्द्रकृपानिधानम् यस्मिन् सृष्टिस्थितिध्वंस निग्रहानुग्रहात्मकम् कृत्यम् पञ्चविधम् शश्वत् भासते तम् गुरुम् भजेत् न गुरोरधिकम् शिवशासनतः न गुरोरधिकम् शिवशासनतः ज्ञेयम् सर्वम् विलाप्येत विशुद्ध ज्ञानयोगतः ज्ञातृत्वमपि चिन्मात्रे नान्यः पन्थ द्वितीयकः यावत्तिष्ठति देहोऽसौ तावत्तेवि गुरुम् स्मरेत् गुरुलोपो न कर्तव्यो निष्ठितोऽप्यद्वये परे ओङ्कारेण न वक्तव्यम् प्राज्ञे शिष्यैः कदाचन गुरोरग्रे न वक्तव्यम् असत्यम् च कदाचन गुरुम् त्वम् कृत्य हुम् कृत्य गुरुम् निर्जित्य वादतः अरण्ये निर्जले घोरे सम्भवेत् ब्रह्मराक्षसः उपभुञ्जीतनो वस्तु गुरोः किञ्चिदपि स्वयम् दत्तम् ग्राह्यम् प्रसादेति प्रायो हेतम् न लभ्यते पादुकासनशय्यादि गुरुणा यदधिष्ठितम् नमस्कुर्वीत तत्सर्वम् पादाभ्याम् न स्पृशेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुपादौ न लङ्घयेत् नोल्बणम् धारयेत् द्वेषम् नालङ्कारांस्तथोल्बणान् गुरुनिन्दा परम् दृष्ट्वा धावयेदथ वारयेत् स्थानं वा तत्परित्याज्यम् जिह्वाच्छेदो क्षमा यदि अप्रियस्य च हास्यस्य नावकाशो गुरोः पुरः न नियोगपरम् ब्रूयात् गुरोराज्ञाम् विभावयेत् मुनिभ्यः पन्नगेभ्यश्च सुरेभ्यः शापतोऽपि वा कालमृत्युभयाद्वापि गुरु रक्षति पार्वती नित्यम् ब्रह्म निराकारम् येन प्राप्तम् स वै गुरुः स शिष्यम् प्रापयेत् प्राप्यम् दीपो दीपान्तरम् यथा गुरोः कृपाप्रसादेन ब्रह्माहमिति भावयेत् अनेन मुक्तिमार्गेण ह्यात्मज्ञानम् प्रकाशयेत् सम्पश्येत् श्रीगुरुम् शान्तम् परमात्मस्वरूपिणम् स्थावरे जङ्गमे चैव सर्वत्र जगतीतले श्रीगुरुम् सच्चिदानन्दम् भावातीतम् विभाव्य च
तन्निदर्शितमार्गेण ध्यानमग्नो भवेत्सु धीः परात्परतरम् ध्यायेत् शुद्धस्फटिकसन्निभम् हृदयाकाशमध्यस्थम् स्वाङ्गुष्ठपरिमाणकम् अंगुष्ठमात्रम् पुरुषम् ध्यायतश्चिन्मयम् हृदि तत्र स्फुरति यो भावः शृणु तत्कथयामि ते विरजम् परमाकाशम् ध्रुवमानन्दमव्ययम् अगोचरम् तथा गम्यम् नामरूपविवर्जितम् तदहम् ब्रह्म कैवल्यम् इति बोधः प्रजायते यथा निजस्वभावेन केयूरकटकादयः सुवर्णत्वेन तिष्ठन्ति तथाहम् ब्रह्म शाश्वतम् एवम् ध्यायन् परम् ब्रह्म स्थातव्यम् यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानात् ब्रह्मैव भवति स्वयम् यदृच्छया चोपपन्नम् ह्यल्पम् बहुलमेव वा नीरागेणैव भुञ्जीथा अभ्याससमये मुदा एकमेवाद्वितीयोऽहम् गुरुवाक्यात् सुनिश्चितम् एवमभ्यसतो नित्यम् न सेव्यम् वैवनान्तरम् अभ्यासान्निमिषेणैव समाधिमधिगच्छति जन्मकोटिकृतम् पापम् तत्क्षणादेव नश्यति न तत् सुखम् सुरेन्द्रस्य न सुखम् चक्रवर्तिनाम् यत्सुखम् वीतरागस्य सदा सन्तुष्टचेतसः रसम् ब्रह्म पिबेद्यश्च तृप्तो यः परमात्मनि इन्द्रम् च मनुते रङ्कम् नृपाणाम् तत्र का कथा देशः पूतो जनाः पूताः तादृशो यत्र तिष्ठति तत्कटाक्षोऽथ संसर्गः परस्मै श्रेयसेऽप्यलम् देही ब्रह्म भवेदेवम् प्रसादाध्यानतो गुरोः नराणाम् च फलप्राप्तो भक्तिरेव हि कारणम् मुक्तस्य लक्षणम् देवी तवाग्रे कथितम् मया गुरुभक्तिस्तथा ध्यानम् सकलम् तव कीर्तितम् गुरुगीतातिगुह्येयम् मयास्ति कथिता शुभा श्रीगुरुम् चिन्मयम् ध्यायन् यामहम् कलये सदा गुरुगीतामिमाम् देवी शुद्धतत्त्वम् मयोदितम् गुरुम् माम् ध्यायती प्रेम्णा हृदि नित्यम् विभावय इयम् चेद्भक्तिभावेन
पठ्यते श्रूयतेऽथवा लिख्यते दीयते पुंभिः भवेद्भवविनाशिनी अनन्तफलमाप्नोति गुरुगीता जपेन तु अन्याश्च विविधा मन्त्राः कलां नार्हन्ति षोडशीम् सर्वपापप्रशमनी सर्वसङ्कटनाशिनी सर्वसिद्धिकरी चेयम् सर्वलोकवशङ्करी दुःस्वप्ननाशिनी चेयम् सुस्वप्नफलदायिनी रिपूणाम् स्तम्भिनी गीता वाचस्पत्यप्रदायिनी कामिनाम् कामधेनुश्च सर्वमङ्गलकारिणी चिन्तामणिश्चिन्तितस्य श्लोके श्लोके च सिद्धिदा मोक्षकामो जपे नित्यम् मोक्षश्रियमवाप्नुयात् पुत्रकामो लभेत् पुत्रान् श्रीकामश्चामिताम् श्रियम् त्रिवारपठनात् सद्यः कारागाराद्विमुच्यते नित्यपाठात् भवेच्च स्त्री पुत्रिणी सुभगाचिरम् अकामतः स्त्री विधवा जपेन्मोक्षमवाप्नुयात् अवैधव्यम् सकामा चेत् लभते चान्यजन्मनि जपेच्चाक्तश्च सौरश्च गाणापत्यश्च वैष्णवः शैवश्च सिद्धिदामेताम् सर्वदेवस्वरूपिणीम् तीर्थे बिल्वतरोर्मूले वटमूले सरित्तटे देवालये च गोष्ठे च मठे बृन्दावने तथा पवित्रे निर्मले स्थाने जपः शीघ्रफलप्रदः शान्त्यर्थम् धारयेत् शुक्लम् वस्त्रम् वस्येथ रक्तिमम् अभिचारे नीलवर्णम् पीतवर्णम् धनागमे गुरुभक्तो भवेत् शीघ्रम् गुरुगीता जपेन तु धन्या माता पिता धन्यो धन्या वंश्या जना अपि धन्या च वसुधा यत्र गुरुभक्तः प्रजायते इदम् रहस्यम् नो वाच्यम् यस्मै कस्मै च न प्रिये अभक्ते वञ्चके धूर्ते पाषण्डे नास्तिके तथा मनसापि न वक्तव्य गुरुगीता कदाचन अत्यन्तपक्वचित्तस्य श्रद्धा भक्तियुतस्य च प्रवक्तव्या प्रयत्नेन ममात्मा प्रीयते तदा गुरवो बहवः सन्ति शिष्यवित्तापहारकाः दुर्लभः स गुरुर्लोके शिष्यसन्तापहारकः ज्ञानहीनो गुरुं मन्यो मिथ्यावादी विडम्बकः स्वविश्रान्तिम् न जानाति परशान्तिम् करोति किम् स्वयं तरितुमक्षमः परान्निस्तारयेत् कथम् दूरे तम् वर्जयेत् प्राज्ञो धीरमेव समाश्रयेत् सद्गुरुनाथ महाराज की सच्चिदानन्दरूपाय
सर्वव्यापिने परमात्मने नमः श्री गुरुनाथाय प्रकाशानन्दमूर्तये सच्चिदानन्दरूपाय कृष्णाय क्लेशकारिणे नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे गुरवे बुद्धिसाक्षिणे यस्य प्रसादादहमेव विष्णुः मय्येव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मतत्त्वं तस्याङ्घ्रिपद्मं प्रणतोऽस्मि नित्यम् तस्याङ्घ्रिपद्मं प्रणतोऽस्मि नित्यम् इति श्रीस्कान्दपुराणे उत्तरखण्डे उमामहेश्वरसंवादे श्रीगुरुगीता समाप्ता। ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शान्ति शान्ति शान्तिः। असतो मा सद्गमय असतो मा सद्गमय असतो मा सद्गमय तमसो मा ज्योतिर्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय मृत्योर्मा अमृतंगमय।